We all know about Valmiki Ramayana consisting of 24,000 verses expounded by sage Valmiki. There is another scholar who has composed in just 200 verses the 7 chapters of the Ramayana that was written by sage Valmiki. This is known as Sri Ramodantam. I have given a brief introduction about this in one of my earlier presentations. I am presenting Sri Ramodantam in 14 episodes. First, the summary of each Kanda, followed by recitation of the slokas in the next. This is the 12th episode dealing with the recitation of the slokas of Yudha Kandam. This is already available as a book and also as an audio book with leading audio booksellers like Google Playbooks and Apple. A few links are given at the description part of this presentation. Please also visit my website at www.ramannitya.com. Yudha Kandam Slokas. अथासङ्गैः कपिगणैः सुग्रीवप्रमुखैः सह निर्ययौ राघवस्तूर्णं तीरं प्राप महोदधेः तदा विभीषणो भ्रात्रा त्यक्तो राममुपागमत् लङ्काधिपत्ये अभ्यषिञ्चते येनं रमोरिमर्दनः उत्तमार्गः समुद्रेण तत्र सेतुं नलेन सह कारयित्वा तेन गत्वा सुवेलं प्राप पर्वतम् ततो राघवनिर्दिष्टाः नीलमुख्याः प्लवङ्गमाः रुरुदुः सर्वतो लङ्कां वृक्षपाषाणपाणयः रावणस्य नियोगेन निर्गतान् युधिराक्षसान् प्रहस्तप्रमुखान् हत्वा नेदुस्ते सिंहविक्रमाः सुग्रीवश्च हनूमांश्च तथा राघवलक्ष्मणौ राक्षसान् सुबहून् युद्धे जघ्नुर्भीमपराक्रमाः रावणिस्तु ततोऽभ्येत्य समरे रामलक्ष्मणौ ननाह नागपाशेन नागारिस्थौ व्यमोचयत् रावणोऽपि ततो युद्धे राघवेण पराजितः कुम्भकर्णं प्रबोध्याशु रामं हन्तुं ययुङ्क्त च ततो वानरसङ्घांश्च भक्षयन्तं निशाचरम् ऐन्द्रेणास्त्रेण रामोऽपि निजघान रणे भृशम् ततो रावणसन्दिष्टौ देवान्तकनरान्तकौ हनूमदङ्गदाभ्यां तु निहतौ अरणमूर्धनि अथातिकायमायान्तं
रथम् आरुह्य वाहिनीम् अर्दयन्तं महाकायम् लक्ष्मणश्चावधीच्छरैः ततो रावणसन्दिष्टः शक्रजित् राघवौ रणे ब्रह्मास्त्रेण च तौ बद्ध्वा वानरांश्चावधीच्छरैः अथ जाम्बवतो वाक्यात् गत्वा चौषधिपर्वतम् मारुतिः च औषधीस्तत्र अदृष्ट्वा कोपं चकारतः भूधरं तं समुत्पाट्य गृहीत्वा पुनरागतः तासां गन्धेन वै सर्वान् राघवादीन् अजीवयत् रावणः कपिभिर्दग्धा पुरीं वीक्ष्य रुषान्वितः न्ययुङ्क्तकुम्भकर्णस्य पुत्रौ हन्तुं च राघवौ अथार्दयन्तौ तत्सैन्यं वीक्ष्यतौ बलशालिनौ कुम्भं रामो वधीत् बाणैः निकुम्भं चात्मजो रवेः ततः करात्मजं तेन रावणेन प्रचोदितम् पीडयन्तं कपीन् बाणैः झगानास्त्रेण राघवः ततः सन्तप्तहृदयः रावणो युद्धदुर्मदम् प्रचोदयामास सुतं युद्धे हन्तुं स राघवौ नगरान् निर्ययौ तूर्णम् इन्द्रजित् असमितिञ्जयः मया सीतां विनिक्षिप्य सर्वेषां मोहनाय वै वानरेष्वपि पश्यत्सु हनूमत् प्रमुखेषु च जघान सीतां खङ्गेन शितेन समितिञ्जयः युद्धं त्यक्त्वा ततः सर्वैः वानरैः सपरीवृतः दुःखितो हनुमान् तत्र यत्र रामो व्रजल्लघु उपगम्याब्रवीत् रामं हनुमान् निखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो मोहमवापसः विभीषणोत सम्प्राप्य दृष्ट्वा रामं च मूर्छितम् विषण्णान् वानरान् वाचा सान्त्वयन् इदमब्रवीत् मिथ्याविषादं सन्त्यज्य जगन्नायक हे प्रभो शृणु मे विहितं वाक्यं ज्ञात्वा रावणिमानसम् दुरात्मना कृता माया राक्षसेन्द्रसुतेन वै निकुम्भिलाजां होमं तु कर्तुं तेनाधुना किल लक्ष्मणं प्रेषयाद्यैव मया सह समन्त्रिणा कृते होमे तत्र रिपुः अजेयो भवति ध्रुवम् उवाच रामः सौमित्रिं राक्षसेन्द्रसुतं जहि गच्छेति शीघ्रं सुहृदा रावणस्यानुजेन सह लक्ष्मणस्तु तदा रामम् आमन्त्र्य स विभीषणः निकुम्भिलां प्रापतूर्णम् इन्द्रजित् यत्र वर्तते अदर्शयत् भ्रातृपुत्रं धर्मात्माथ विभीषणः लक्ष्मणो भेदयामास
राक्षसाञ्चरसञ्चयैः कृत्वा चिरं तत्र युद्धम् ऐन्द्रेणास्त्रेण वैरुषा शिरश्चिच्छेदसौमित्रिः दशाननसुतस्य हि ससुतस्य वधं श्रुत्वा रावणः शोककर्षितः नष्टधैर्यो विह्वलाङ्गो विललापाकुलेन्द्रियः निरर्थकं तु मज्जन्म जल्पितं च निरर्थकम् येनाहमद्य पश्यामि हतम् इन्द्रजितं रणे गतोऽसि हतः शूरा मानुषेण पदातिना राज्याद्भ्रष्टेन दिनेन त्यक्त्वा मां पुत्रजीवितम् इन्द्रं जित्वा तु तं बद्ध्वा लङ्कामानीय वैबलात् अकरोस्त्वं प्रतापेन कारागृहनिवासिनम् मोचयामास ब्रह्मा त्वां सान्त्वयित्वा पराधिपम् तादृक्त्वं कुत्र मां त्यक्त्वा गतोऽद्य सुदुरासदः किं करिष्याम्यहं पुत्र क्व गच्छामि वधाधुना नय मां यत्र गन्तासि तत्र तेन विलम्बनम् लोकेषु त्वः समो नास्ति तादृशस्य पितास्म्यहम् इत्याशया स्थितं पुत्र गर्वितेन मया त्रयी धूम्राक्षो वज्रदंश्रश्च कुम्भकर्णप्रतापवान् राक्षसा निहताः सर्वे प्रहस्तप्रमुखा अपि अनादृत्य तु तान् सर्वान् राक्षसान् प्रहृतानपि अवष्टभ्यबलं पुत्र सुखेनावस्थितो तव इत्येवं बहुधा तत्र विलप्य स तु रावणः अन्तर्नियम्य दुःखानि कोपं चक्रे सुदारुणम् रथं सूते ममग्रे त्वं क्षिप्रं कुरु दयैषिणः रामं सलक्ष्मणं हन्तुं निर्गमिष्याम्यहं गृहात् इत्युक्त्वा रथमारुह्य शीघ्रम् असरतिबाहितं रामेण सह सङ्गम्य युद्धं चक्रे सुदारुणम् ततो मातलिना नीतं रथमैन्द्रं समारुहन् रराजरामो धर्मात्मा हृदयस्थो यथा रविः चकार युद्धं तुमुलं देववृन्दे च पश्यति सीताहरणजात् कोपात् रामो धर्मभृतां वरः अथागस्त्यस्य वचनात् रावणं लोककण्टकम् जघान रामो लक्ष्मीवान् ब्राह्मेणास्त्रेण तं रणे मन्दोदरीवदं श्रुत्वा भर्तुप्रियतरस्य सा विललापेरणं गत्वा कुररीव वृषातुरा विभीषणोत रामेण सन्दिष्टः सखराक्षतैः चकार दहनं तस्य रावणस्य गतायुषः अथाग्निवचनात् सीतां रामो वीक्ष्य सुनिर्मलां सन्दिष्टो देववृन्दैश्च जग्राह पितृसन्निधौ तवैव युक्तं कर्मैतत्
सर्वलोकभयङ्करम् तद्वैदेह्या कृते राम सा तु लक्ष्मीर्भवान् स्वभूः इत्येवं देवसङ्गैश्च मुनिभिश्चाभिपूजितः लक्ष्मणश्च तुतोषाथ रामो विश्वासमाययौ विभीषणस्य धर्मात्मा सत्यसन्ध उदारधीः कारयामास लक्ष्मीवान् अनुजेनाभिषेचनम् ततः पुष्पकमारुह्य सह मित्रैर्जगत्पतिः भार्यानुजाभ्यां सहितः किष्किन्धां प्राप राघवः किष्किन्धानिलयाः सर्वाः कपीनां योषितप्रियाः सीताकुतूहलात् पुष्पं विमानं ताः समारुहन् अथ दाशरथि श्रीमान् भरतं द्रष्टुमिच्छया भरद्वाजाश्रमं प्राप्तः तत्र तेन निवारितः भरतस्यान्तिकं रामः प्रेषयामास मारुतिम् रामस्य दर्शनात् वह्नि प्रवेशं काङ्क्षतो भृशम् तत्र तेन मुनीन्द्रेण सानुजः ससुहृद्गणः सन्तोषविवशेनाथ रामोऽपि विधिपूजितः रामोत सहसङ्गम्य भरते नारिघातिना अयोध्यां प्राविशत्तूर्णं मातृभिश्चाभिनन्दितः अथायोध्यानिवासास्ते जनाः सर्वेऽपि तोषिताः अभिगम्य ब्रुवन् रामं धन्या वयमिति द्रुतम् चातकास्तु घनान् दृष्ट्वा मयूराश्च यथा शिशून् आसाद्य मातरस्तोषं तथा प्रापुर्जना भुवि अथाभिषेकं रामस्य वसिष्ठाद्या उदान्विताः सहिता मन्त्रिभिर्चक्रुः वसवो वासवं यथा अभिषेकोत्सवे सर्वे सुग्रीवाद्या कपीश्वराः यथार्हं पूजितास्वासन् सगन्धाम्बरभूषणैः विशिष्य मुक्ताहारेण सीतया हनुमान् मुदम् पूजितश्च तथा लेभे यथा सीतावलोकने सर्वासां वानरीणां च कौसल्या पुत्रवत्सला भूषणैः भूषयामास वस्त्रचन्दनकुङ्कुमैः रामाज्ञयात सर्वेऽपि सुग्रीवादिप्लवङ्गमाः किष्किन्धां लेभिरे कृश्रात् श्रीरामविरहातुराः अतिभक्तो दीर्घजीवी लङ्का समरसाधकः अनुज्ञातस्थ रामेण लङ्कां प्रायात् विभीषणः पितुः सिंहासनं प्राप्य भ्रातृभिः सहितो नगः विरराज तथा रामः यथा विष्णुस्त्रिविष्टपे लक्ष्मणानुमते रामो यौवराज्यं तु दत्तवान् भरताय प्रमेयाय प्राणात् प्रियतरायतः चत्वारस्ते महात्मानः सभार्या
रघुसत्तमाः केसतारो यथा चन्द्रः तथा रेजुस्वपत्तने